श्रीवासुदेवाभिधानस्तोत्रं परमं पावनं पुण्यं वेदज्ञं वेदमन्दिरं विद्याधारं मखाधारं प्रणवं तं नमाम्यहं निरावासं निराकारं सुप्रकाशं महोदयं निर्गुणं गुणकर्तारं प्रणवं तं नमाम्यहं गायत्री सामगायन्तं गीतज्ञं गीतसुप्रियं गन्धर्वगीतभोक्तारं प्रणवन्तं नमाम्यहं महाकान्तं महोत्साहं महामोहविनाशनम् अचिन्वन्तं जगत्सर्वं गुणातीतं नमाम्यहं भाति सर्वत्रयो भूत्वा भूतानां भूतिवर्धनः समभागाय सद्धर्मं नमामि प्रणवं हरिं विचारवन्तं वेदरूपं तं यज्ञाख्यां यज्ञवल्लभं योनिं सर्वस्य लोकस्य ओंकारं प्रणमाम्यहं तारकं सर्वलोकानां नवरूपेण विराजितं संसारार्णवमग्नानां नमामि प्रणवं हरिं वसते सर्वभूतेषु एकरूपेण नैकधा धाम कैवल्यरूपेण नमामि वरदं सुखदं सूक्ष्मं सूक्ष्मतरं शुद्धं निर्गुणं गुणनायकं वर्जितं प्राकृत्यैः भावैः वेदाख्यं तं नमाम्यहं देवदैत्यवियोगैश्च वर्जितं तुष्टिभिस्तदा वेदैश्च योगिभिर्ध्येयं तमोंकारं नमाम्यहं व्यापकं विश्ववेत्तारं विज्ञानं परमं पदं शिवं शिवगुणं शान्तं वन्दे प्रणवमीश्वरं यस्य मायां प्रविष्टास्तु ब्रह्माद्याश्च सुरासुराः न विन्दन्ति परं शुद्धं मोक्षद्वारं नमाम्यहम् आनन्दकन्दाय च केवलाय शुद्धाय हंसाय परावराय नमोऽस्तु तेऽस्मै गुणनायकाय श्रीवासुदेवाय महाप्रभाय नारायणं दुःखविनाशनन्तं मायाविहीनं सकलं गुणज्ञं यं ध्यायमानाः सुगतिं व्रजन्ति तं वासुदेवं सततं नमामि।